नमस्कारः मित्राणि, सर्वे कथं सन्ति? पूर्वकाले सत्यस्य विषये शृण्मश्चेत् हरिश्चन्द्रस्य नाम वदामः, दानस्य विषये शृण्मश्चेत् कर्णस्य नाम वदामः, परन्तु त्यागस्य विषये शृण्मश्चेत् कस्य नाम वदामः इति अनया कथया ज्ञास्यामः। प्राचीनकाले भारते रन्तिदेवः इति महाराजः आसीत्। दानकार्येण सः दरिद्रः भवति। बहूनि दिनानि यावत् भोजनमपि न प्राप्नोति। एकस्मिन् दिने रन्तिदेवः किञ्चित् अन्नं जलं च प्राप्नोति। महाराजः सन्तोषेण भोक्तुं खादितुम् उपविशति। तदा एकः अतिथिः तत्र आगच्छति। सः रन्तिदेवस्य समीपे भिक्षां याचति। दयालुः रन्तिदेवः अन्नस्य एकं भागं तस्मै ददाति। अतिथिः सन्तोषेण गच्छति। महाराजः पुनः भोजनार्थम् उपविशति। तदा अन्यः दरिद्रः तत्र आगच्छति। सः अपि भिक्षां याचति। करुणालुः महाराजः पुनः अन्नस्य एकं भागं तस्मै यच्छति। दरिद्रः आनन्देन गच्छति। रन्तिदेवः पुनः भोजनार्थम् उपविशति। तदा अपरः भिक्षुकः शुनकैः सह आगच्छति। सः अपि शुनकार्थं भिक्षां प्रार्थयति। कृपालुः रन्तिदेवः अवशिष्टम् अल्पम् अन्नं तस्मै ददाति। अतिथिः हर्षेण गच्छति। इदानीं महाराजस्य समीपे केवलं जलम् अस्ति। सः जलं पिबामीति चिन्तयति। तदा अन्यः याचकः आगच्छति। सः जलं ददातु इति प्रार्थयति। करुणासागरः महाराजः तस्मै जलं यच्छति। याचकः प्रमोदेन ततः गच्छति। एवं महाराजः अन्येभ्यः सम्पूर्णं दानं कृत्वा त्यागमूर्तिः इति प्रसिद्धः भवति। अनया कथया किं ज्ञास्यामः नाम, जीवने परोपकारः एव महत्तमः धर्मः। रन्तिदेवः यत्किमपि प्राप्तवान् तत् सन्तोषेण भोक्तुम् इच्छति स्म, किन्तु परोपकाराय तत् त्यक्तवान्। भवन्तः अपि रन्तिदेवात् त्यागिनः दयालुकः च भूत्वा स्वजीवनं सफलं सार्थकं च कुर्वन्तु। त्यागमूर्तिः रन्तिदेवः इति कथां श्रुतवन्तः खलु? कथा रमणीया आसीत् किल?